हरि ओङ्कटेशस्तव राजः नारद उवाच देवदेवस्य लोकवन्द्यस्य वैहरेः पारिजातप्रसूनानां नीचयैः पूरिताञ्जलीन् अर्पयन् वेङ्कटेशस्य पादाम्बोजयुगे रमन् जगौ जगत्तारयितं वेङ्कटस्थवराजकम् श्रीहनुमानुवाच नित्योत्सवाय नित्याय सत्यज्ञानस्वरूपिणे खलु कलुषिचित्तानां प्राणिनामगपञ्जरं भञ्जयित्वा भवाम्बो देहि कुरु वेङ्कटरक्षणं जाग्रस्वप्नसुषुप्तिश्चेत्यवस्तात्रयभेदतः मूढस्य जीवलोकस्य बाल्यकौमारयौवनाद् विषयासक्तचित्तस्य कुरु वेङ्कटरक्षणम् मनोवाकाय कर्मभ्यः कुर्वतो अहर्निशं मम कर्मज्ञानेन्द्रियैर्वेगाद्विषयेष्वन्नुधाविभिः वर्तमानस्य संसारे कुरु वेङ्कटरक्षणं स्नानसन्ध्याविहीनस्य विषयासक्तचेतसः विमुखस्य पदाब्जेतु भ्रमतो अहर्निशं मम अज्ञस्य पशुवृत्तेश्च कुरु वेङ्कटरक्षणं भवदर्चाविहीनस्य पञ्चयज्ञाद्यकुर्वतः उपेक्षकस्यातितीनां नित्यं मृष्टान्नमश्नतः शिष्णोदरपरस्य परस्यत्वं कुरु वेङ्कटरक्षणम् श्रौतस्मार्ताग्निहीनस्य स्नानसन्ध्याक्रियादिभिः आमश्रादाद्यकर्तुश्च हव्यकव्यविलोपिनः इत्यतश्चैः कंसौख्यं कुरु वेङ्कटरक्षणं पित्रोश्रादविहीनस्य सोदरं वरणस्य च पाकभेदं पङ्क्तिभेदं पक्षपातं च कुर्वतः इच्छतः पुत्रधारेषु कुरु वेङ्कटरक्षणम् अपात्रे पात्रबुद्ध्या च पात्रे चापात्रबुद्धितः जुगुप्सया च धिक्कारा त्वद्भक्तावज्ञायापि च ऐश्वर्यमदमत्तस्य कुरु वेङ्कटरक्षणं सभायां सभ्यलोकेषु संस्थितेषु महस्वपि वेदाशास्त्रार्थतत्त्वज्ञेष्वहङ्कारपरस्य मे चतुभ्यर्हणं चाग्रे कुरु कुरुवेङ्कटरक्षणं हित्वाचारं स्ववर्णोक्तं केवलोदरपूर्तये ơi... सेवया लेक्यवृत्या च निचवर्णाश्रयेण च कुक्षिम्बरस्य मे पापात् कुरुवेङ्कटरक्षणं मठस्याधिपतिर्भूत्वा देवब्राह्मणदूषणम् अधिकारं देवलानां पौरोहित्यं च कुर्वतः ग्रामयाजककृत्या च कुरु वेङ्कटरक्षणं देवद्विजगुरुप्राज्ञानिन्दनं कुर्वतो मम मातापित्रोः परित्यक्तुः श्वश्रुश्शुरयोः सदा कुर्वतो वचनं पापात् कुरु वेङ्कटरक्षणं पापात दिवापर्वसु सन्ध्यासु रजः श्राद्धकर्मणि उपवासे व्रते भार्यां गच्छतु ज्ञानिनः पशोः कामुकस्य परस्त्रीषु कुरु वेङ्कटरक्षणं गणानां गणिकानां च दत्तं युद्ग्रामायाजकात् पिशाचभूतप्रेतानामुद्दिश्य त्यक्तमेव च बलेर्निराजितानां च निन्दितानां तथैव च भुञ्जतो मम दुर्बुद्धेः कुरु वेङ्कटरक्षणं कन्यागोजाविमहिषी करोष्ट्राश्वादिविक्रियम् स्नुषा <णुणा> भार्यासुतानां च निर्व्याजात्यागमेव च तिलेक्षु यन्त्रकरणं कुर्वतो मम दुर्मते तैलादिविक्रियं कर्तुः कुरु वेङ्कटरक्षणम् एकदश्यामन्नमुत्तरन्नुल्लङ्घ्यं च पारणं कुर्वतस्तु तता तस्यां दिवास्वापं स्वापं च कुर्वतः एकादश्यामहोरात्रं जागरं चाप्यकुर्वतः मूढस्य मम बोधेन कुरु वेङ्कटरक्षणं पाठे पुराणे वेदे च पारायणपरेऽपि च गीतासहस्रपठने व्रते च हरिपूजने हरिर्निराजने काले स्मरणे च भवत्यपि अनादरणशीलस्य कुरु वेङ्कटरक्षणं पत्रं पुष्पं फलं शाकमाप यावद्गृहे भवेत् तन्मेत्राणपि हतीनागातान् स्वगृहान् अपि असन्तषयोतो लोकान् यतीन् साधुजनानपि क्रियामूढस्य दुर्बुद्धेः कुरु वेङ्कटरक्षणं हेतुवादेन दम्भेन निन्दया दूषणेन च विप्राणां देवतानां च दुरन्नस्य परिग्रहान् जीवतो वञ्चयन् लोकान् परमार्तमजानतः श्वकाकबकवृत्तेर्मे कुरु वेङ्कटरक्षणम् आशयाधनिकद्वारीनिवासाद्भ्रंसितादपि नीचसेवामनुप्राप्य स्वामीन्दन्योऽसि सुप्रद वरेण्यो धातृवर्यस्तुतमिति कापुरुषानपि सुवन्कुक्षिं पूरयतः कुरु वेङ्कटरक्षणं पैशून्यं चैव दैन्यं च दास्यं वेश्यानुकूलतां सामर्थ्येन सदा कुर्वन् तन्मूलोपजीवनम् कुर्वतो साधुकर्माणि कुरु वेङ्कटरक्षणं नटनर्तकविद्यासु ह्याभिचारिककर्मसु जारचौर्युतकेषु लोलुपस्य दुरात्मनः हत्ययागोद्विजस्त्रीणा महापातकिनो मम उपपातकयुक्तस्य कुरु वेङ्कटरक्षणम् अग्निं गरं च शस्त्रं च पाषाणं गलबन्धनं प्रयुज्य कुर्वतो हिंसां जारगर्भं निपात्य च पतिवश्यं सपत्नीनां विद्वेषं च परस्परं मित्रभेदं कूटसाक्ष्यं अन्यायं व्यवहारिके कुर्वतो द्रव्यलोभेन कुरु वेङ्कटरक्षणं विश्वस्य जारिणीं पत्नीं योनिलोभेन लोभतः राजपुत्रान् पालयतो ज्ञात्वा पत्नीं च जारिणीं स्ववंशं पतितं कुर्वन् हद्य पातयतः पितॄन् नाशकस्य स्वंशानां कुपुत्रस्यापकारिणः पतितस्य महापापात् कुरु वेङ्कटरक्षणं ऋणापहरणं तद्वन्निक्षेपहरणं तत बलात्कृत्य परस्त्रीणां स्वर्णरौप्यसुवाससां देवब्राह्मणवस्तूनां हरणं चापि कुर्वतः दृप्तस्यापश्यतः पापं कुरु वेङ्कटरक्षणम् देवब्राह्मणवृत्तीनां विच्छेदं कुर्वतः उत्ताय सदा उत्तायचोषसहकाले सदा चानृतवादिनान् पुरुष सदा पुरुषभाषस्य सदा वैदुर्मुखस्य मे षठस्य छातिमूर्खस्य कुरु वेङ्कटरक्षणं धातु च लुब्धस्य विभवे सम्भवत्यपि परान्नपरिपुष्पस्य कदन्नं भुञ्जतो गृहे संक्षिप्य संग्रहं कर्तुः कणशोऽप्यणुवै महत् भूमौ निक्षिप्य तं चार्तं रक्षतो मेऽपिशाचवत् अदातुरपि चाभोक्तुः कुरु वेङ्कटरक्षणं जन्ममृत्युजरारोगैः पीडितस्याति दुःखतः बहुप्रजा सक्तस्य दरिद्रस्याति तर्शतः न किञ्चित् पूर्वकर्मानुभुञ्जतः भ्रममाणस्य संसारे कुरु वेङ्कटरक्षणम् नानायोनिश्वनन्तासु नानाजातिषु केवलं भ्रमन् भ्रमन्न कुत्रापि अप्राप्यैव हि तारकम् आर्तस्य भ्रममाणस्य यन्त्रबद्धोपशोरिव मम मूढस्य दुर्बुद्धेः कुरु वेङ्कटरक्षणं साधुसेवाविहीनस्य दुष्टसङ्गरतस्य च सन्मार्गपरिभ्रष्टस्य सदा दुर्मार्गवर्तिनः संसारे गौहरे पत्नीपुत्रमित्रादिदस्युभिः व्यसने दह्यमानस्य पाशबद्यस्य मे पशोः आपश्यतो रक्षमाणां कुरु वेङ्कटरक्षणं भूत्वा त्वं शरणं भूमं दत्वां भक्तिदृढां त्वयि कृत्वा दासानुदासं मां कुरु वेङ्कटरक्षणं मा पुनर्जन्ममरणे भवेतां वेङ्कटेश्वरः तव प्रतिज्ञामद्भक्ता नश्यन्तीत्यपि क्वचित् इति सञ्चिन्त्य मनसा कुरु वेङ्कटरक्षणं किं देव कुरुते माता क्षान्त्वार्बकपालनं मे परादं तथा क्षान्त्वा कुरु वेङ्कटरक्षणं कृतपरादिनमपि न मां वेङ्कटरक्षसे प्रतिज्ञाते भक्तलोके कथमुज्ज्वलिता भवेत् येन परादस्त्वकृतः प्रतिज्ञा तत्परेति चेत् न चास्ति त्रिषु लोकेषु रक्षको न परादितः तस्मात् सर्वपराधित्वा त्वामेव शरणं गतः वेङ्कटनन्याभावेन रक्षरक्षनमोऽस्तु ते श्रीनारदः इति प्रत्यञ्जलिः स्तोत्रैः स्तुवन्वेङ्कटनायकं रतादिरूढं रमणं पूजयामासमारुतिः एवं श्रीवेङ्कटाधीशोऽप्याञ्जनेयकरार्चितः ददौ वरं हनुमते सन्तुष्टः स रमापतिः श्रीनिवासः साधुस्तुतोऽहं भवता पूजितश्च नमस्कृतः हनुमन् यस्त्वया प्रोक्तं स्तवराजोऽयमोत्तमः तेन मां ये स्तविष्यन्ति प्रातः प्रातर्दिने दिने, दिने। सर्वपापविनिर्मुक्तो भविष्यति न संशयः श्रीनारदः वेङ्कटस्तव राजोऽयं सर्वाघौ गविनाशकः पठतां शृण्वतां चापि भुक्तिमुक्तिफलप्रदः प्रातः स्नात्वा शुचिर्नित्यं भक्त्या यः पटते नरः हनुमतः प्रसादेन न तस्यापद्भवेत् क्वचित् इति दत्तवरो देवो जगामपुरतो रतः ಹನುಮನಪಿ ದೇವಾ ನಮಸ್ಕೃತ ಮಹಾತ್ಮನೆ ವೆಂಕಟೇಶಯ ಕರ್ಪೂರಕಲೀವನ ಮನ್ಮಗತ್ ಇಬ್ರಹ್ಮಾಂಡಪುರಾಣ ವಸಿಷ್ಠನಾರದ ಶ್ರೀ ವೆಂಕಟೇಶವ ರಾಜ ಹರೇ ಕೃಷ್ಣ ಆತ್ಮೀಯರೆ ನೀವು ಇಷ್ಟೊತ್ತು ಕೇಳಿದ್ದು ವೆಂಕಟೇಶ ಸ್ತವರಾಜ ಈ ಸ್ತವರಾಜವನ್ನು ಇನ್ನು ಮುಂದೆ ಬರುವ ನವರಾತ್ರಿ ಸಮಯದಲ್ಲಿ ಹೇಳೋದ್ರಿಂದ ಅಥವಾ ಕೇಳೋದ್ರಿಂದ ತುಂಬ ವಿಶೇಷ ಫಲ ಶೀಘ್ರವಾಗಿ ಸಿಗುವುದು ಪಾಪಗಳ ಪಶ್ಚಾತ್ತಾಪ ಹಾಗೂ ಪ್ರಾಯಶ್ಚಿತ್ತವಾಗಿರುತ್ತೆ ಇದ್ದು ಎಲ್ಲ ಪಾಪ ಕಳೆದು ಭೋಗ ಭಾಗ್ಯ ಸಮೃದ್ಧಿ ಉಂಟಾಗುತ್ತವೆ ವೆಂಕಟೇಶನ ಜತೆ ಹನುಮಂತನ ಅನುಗ್ರಹವೂ ದೊರಕುತ್ತದೆ ಒಳ್ಳೆಯ ಆರೋಗ್ಯವೂ ಸಿಗುವುದು ಇದನ್ನು ಕೇಳುವುದಾದರೆ ಎಲ್ಲೋ ಟಿ ವಿ ಇಟ್ಟು ಎಲ್ಲೋ ಕೆಲಸ ಮಾಡ್ತಾ ಮಾತಾಡ್ತಾ ಕೇಳೋದಲ್ಲ ದೇವರ ಕೋಣೆಯಲ್ಲಿ ಕುಳಿತು ಮನಸ್ಸಿಟ್ಟು ಕೇಳಬೇಕು ಕಡಿಮೆ ಪಕ್ಷ ಮೂರು ಸಲವಾದರೂ ಕೇಳಬೇಕು ಹೇಳುವವರು ದಿನಾಲೂ ಬೆಳಗ್ಗೆ ಸ್ನಾನ ಮಾಡಿ ಹೇಳಬಹುದು ಕಲಿಯುಗದಲ್ಲಿ ಪಾಪಕ್ಕೇನೂ ಕಡಿಮೆ ಇಲ್ಲ ಆಗಾಗ ಪ್ರಾಯಶ್ಚಿತ್ತ ಮಾಡಿಕೊಳ್ಳೋದು ಅತಿ ಅಗತ್ಯ ಬೇರೆಯವರು ಮಾಡಿದ ಪಾಪವನ್ನು ಕೇಳಿದರೂ ಪಾಪ ನೋಡಿದರೂ ಪಾಪ ಹಾಗಿರುವಾಗ ದಿನಕ್ಕೆ ಎಷ್ಟು ಪಾಪ ಮಾಡುತ್ತೇವೆ ಲೆಕ್ಕ ಹಾಕ್ಕೊಳ್ಳಿ ರಾಧೆ ರಾಧೆ ಅದಕ್ಕಾಗಿ ಇಂಥ ಪ್ರಾಯಶ್ಚಿತ್ತ ಸ್ತೋತ್ರ ಮಂತ್ರ ಜಪ ಯಜ್ಞಗಳನ್ನು ಮಾಡುತ್ತಾ ಇರಬೇಕು ಧನ್ಯವಾದಗಳು ಹರೇ ಕೃಷ್ಣ